Please like and subscribe Tanisha's Classics and press the bell icon. ॐ गङ्गणपतये नमः। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरमहागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः श्रीऋणहरमहागणपतिर्देवता ग्लौं बीजं ग शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ॐ गणेश अङ्गुष्ठाभ्यां नमः। ऋणं छिन्धि तर्जनीभ्यां नमः। वरेण्यं मध्यमाभ्यां नमः। हुं अनामिकाभ्यां नमः। नमः कनिष्ठिकाभ्यां नमः। फट् करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासाः। ध्यानम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवम्। अथ पञ्चपूजा। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितफलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चित सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। हिरण्यकाशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिताः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मन्त्रो यथा। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनाः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। इति श्रीकृष्णयामलतन्त्रान्तर्गतं ऋणहरगणपतिस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अस्य श्रीऋणमोचनमहागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप्छन्दः श्रीऋणमोचकमहागणपतिर्देवता मम ऋणमोचनमहागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिपाशाङ्कुशेष्ठाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं। ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तमेकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीऋणमोचनमहागणपतिस्तोत्रं सम्पूर्णम्।